जय श्री कृष्ण. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते ततोऽद्येवेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. क्षेत्रज्ञे चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रक्षेत्रज्ञयोर्ज्ञाने यत्यज्ञानं मतं मम. तच्चैत्रे यदा तच्च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तस्मासेनं मे शृणु. ऋतुभि ऋषिभिर्बहुधा गीते छन्दोभिर्विविधः पृथक्. ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशेकेञ्च पञ्चचेन्द्रियगोचरः. इच्छाद्वेषसुखं दुःखं सङ्घातश्चेतना धृतिः. एतच्चैत्रं समासेन सविकारमुदाहृतम्. मदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः. इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च. जन्म मृत्युजरा व्याधि दुःखदोषाणुदर्शनम्. असक्तिनं भिष्वङ्ग पुत्रदारगृहादिषु. नित्यं च समचित्तत्वम् इष्टनिष्टोपपत्तिषु. मयि चानन्ययोगेन भक्तिरव्यभिचारिणी. विविधदेशसेवित्वम् संसिदिम्. आध्यात्मज्ञाननियतं तत्त्वज्ञानार्थदर्शनम्. एतज्ज्ञानमिति प्रोक्तम् अज्ञाने यदतोऽन्यथा. ज्ञेयं यत्तत् प्रभवक्ष्यामि यज्ञात्वामृतमश्नुते. अनादिमत् परमं ब्रह्म न त- न स- न सत्तन्नासदुच्यते. सर्वतः पाणिपादं सर्वतोक्षिशिरो मुखम्. सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्. असक्तं सर्वभृच्चैव निर्गुणं गुणभृत् भोक्तृ च. बहिरन्तश्च भूतानाम् आचरञ्चरमेव च. सूक्ष्मात् तत्त्वद्विज्ञेयं दूरस्थैश्चरित चर- चन्- चान्तिके च तत् अविभक्तेन च भूतेषु विभक्तिमिव च स्थितम्. भूतभूत भूतभूर्तृ च तज्ज्ञेयं प्रासिष्णु प्रभविष्णु च. ज्योतिषामपि ता ज्योतिस्तमसः परमुच्यते. ज्ञानज्ञेयज्ञानगम्यं हृदि सर्वस्य विष्ठितम्. इति क्षेत्रं तथा ज्ञानज्ञेये चोक्तं समासतः. मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते. प्रकृतिं पुरुषं चैव विद्धि उभावपि. विकारश्च गुणश्चैव विद्धि प्रकृतिसम्भवान्. कार्याकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते. पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते. पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्. कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु. उपद्रष्टानुमन्ता च भारता भोक्ता महेश्वरः. परमोत्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परमः. य एव वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते. ज्ञानिनात्मनि पश्यन्ति केचिदात्मानमात्मना. अन्यसाङ्ख्येन योगेन
कर्मयोगेन चापरे अन्ये त्वेमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्तेव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समः सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनिश्यत्स्व विनिशत्स्व विनिश्यन्त्यं यः पश्यति स पश्यति समपश्यन् हि सर्वत्र समव्यस्तिमि व्यवस्थितमीश्वरं न हि हिनस्त्यात् मनात्मानं ततो याति परां गतिं प्रकृतेयेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थामनुपश्यति तत् एव च विस्तारं ब्रह्म सम्पद्यते तदा अनिदित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते Sorry. इति क्षेत्रं तथा ज्ञानं ज्ञेये चोक्तं समासतः नाही नाही ते झालं यथा सर्वगतं यथा सर्वागतं सूक्ष्मात् आकाशन्नोऽपि लिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः क्षेत्रक्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरे ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः ओम श्रीकृष्णार्पणमस्तु जय श्री कृष्ण जय श्री कृष्ण भाई.